नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। इको एणचि एचो यवायावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृतिधातौ वा सुप्यापि शलेः औतोंशसोः एङि पररूपम् ओमाङोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडितेडाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च रत उत ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हषि च। लघुसिद्धान्तकौमुद्याः अच्सन्धिप्रकरणे अस्माभिः एकादेशसन्धयः एकः पूर्वपरयोः इत्यारभ्य पूर्वपरयोः एकः आदेशः विधीयते। तेषु सन्धिषु गुणसन्धिः वृद्धिसन्धिश्च अस्माभिः अधीयमानः अस्ति। आद्गुणः इति गुणसन्धिविधायकं सूत्रम्। अवर्णादचिपरे पूर्वपरयोः गुणः एकादेशः भवति इति सूत्रार्थः। गुणो नाम कः? अदेङ्गुणः। अ ए ओ ह्रस्वस्य अकारस्य दीर्घयोः एकार ओकारयोः गुणः इति संज्ञा भवति। ते वर्णाः यत्र आदेशाः भवन्ति सः गुणसन्धिः। अ अथवा आ अवर्णात् इकारे परे एकारः आदेशः, उकारे परे ओकारः, ऋकारे लकारे वा परे अकारः गुणः आदेशः भवति। स च उरण् रपरः इत्यनेन रपरः भवति। अतः अर् अल् इति आदेशः भवति। ततः परं वृद्धिरेचि इति सूत्रम् अधीतम्। आत् एचि परे अवर्णात् ए ओ ऐ औ एतेषु वर्णेषु परेषु वृद्धिः एकादेशः भवति। वृद्धिः इत्युक्ते वृद्धिरादैच् आ ऐ औ इति त्रयाणां वर्णानां वृद्धिः इति संज्ञा भवति। ततः वृद्धिविधायकम् अपरं सूत्रम् अधीतम् एत्येधत्यूट्सु इति। अवर्णाद् एजाद्योः एत्येधत्योः ऊठि च परे पूर्वपरयोः वृद्धिः एकादेशः भवति इति सूत्रार्थः। कः अर्थः? तत्र अवर्णः अस्ति, ततः एजादि इण् धातुः अत्र एति इत्यनेन इण् गतौ इति धातुः उच्यते। एति इतः यन्ति, एषि इतः इथ इत्यादि लट्लकाररूपाणि। तत्र एति इत्यनेन इण् धातुः, तस्य धातोः यत्किमपि रूपं भवितुम् अर्हति। एवमेव एधति इत्यनेन एध धातुः उच्यते। एधते एधेते एधन्ते इत्यादि तस्य रूपाणि सर्वाणि अत्र अन्तर्भवन्ति। एतेषु परेषु ऐकारः आदेशः भवति। पुनश्च ऊठ् इत्यस्ति, ऊठि परे वृद्धिः भवति। अकार ऊकारयोः औकारः वृद्धिः भवति इति सूत्रार्थः। तत्र ऊठः विषये बहुविधाः प्रश्नाः सन्ति इति ज्ञातं। तत्र अहं दर्शयामि, किन्तु एतद् अवगन्तव्यम्,
यत्र भिन्नयोः पदयोः मध्ये सन्धिः भवति तत्र अवगमनं सुलभं भवति, यतोहि अस्माकं परिचितानि तानि पदानि भवन्ति। किन्तु यथा मया आदौ एव उक्तं, सन्धिः भिन्नयोः पदयोः मध्ये एव भवति इति नास्ति, एकस्य पदस्य मध्ये अपि सन्धिः भवति। तदा तत्र पूर्वं प्रक्रियायां किं किम् आसीत् इति ज्ञात्वा एव अस्माभिः सन्धिः कर्तुं शक्यते। यथा नै अकः इति आसीत्, यान्तवान्तादेशसन्धौ अपि दृष्टवन्तः। तत्र नै इति कथं भवति, अकः इति कथं भवति इति ज्ञातुं किञ्चित् पूर्वं गन्तव्यं भवति। एवमेव अत्रापि पृष्ठं वहति इति पृष्ठवाः इति हकारान्तं प्रातिपदिकं भवति। तत्र द्वितीया विभक्तौ बहुवचनप्रत्ययः शस् इति कश्चित् प्रत्ययः अस्ति, सः सुप् प्रत्ययः। पृष्ठवाः अस् इति भवति। पृष्ठवाः इति प्रातिपदिकम्, अस् इति प्रत्ययः। अत्र यत् प्रदर्श्यते तद् ज्ञातव्यं स्मर्तव्यम् इति नास्ति, अवगमनार्थं मया अत्र उच्यते। तत्र किं भवति, अत्र वाः इति यः अस्ति तस्य वाह ऊठ्, वस्तुतः अत्र पृष्ठं वाहयति इति भवेत्, यतोहि निजन्तं भवति। तत्र वाह इति यत्र अस्ति तत्र वाह ऊठ् इत्यनेन ऊठ् इति आदेशः भवति। ऊकारः आदेशः। ठकारस्य तस्य हलन्त्यम् इत्यनेन इत्संज्ञा भवति, लोपः भवति, अतः ठकारः न श्रूयते। ऊकारः वकारस्य स्थाने आदेशः भवति, स एव ऊठ्। वाह ऊठ् इत्यनेन वकारस्य स्थाने ऊकारादेशः कृतः। पृष्ठ ऊ आह् अस् इति भवति। तदनन्तरं सम्प्रसारणाच्च इति सूत्रमस्ति। इदमपि सूत्रम् अत्रैव अस्ति। एकादेशाधिकारे अमिपूर्वः इत्यनन्तरं सम्प्रसारणाच्च इति भवति। अस्य सम्प्रसारणम् इति संज्ञा अस्ति। सम्प्रसारणम् इति व्याकरणशास्त्रस्य यथा वृद्धिः गुणः एवं सम्प्रसारणम् इति काचित् संज्ञा। इदं सम्प्रसारणम्, अतः अत्र ऊकारस्य आकारे परे ऊह् इत्येव भवति। सो ऊ आ एतयोः स्थाने ऊ इति पूर्वरूपम्। सो ऊकारात् आकारे परे पूर्वरूपं, पूर्वं यः वर्णः अस्ति ऊकारः स एव आदेशः भवति इत्यतः पृष्ठ ऊह् अस् इति भवति। इदानीम् अस्यां स्थितौ अत्र पृष्ठ इत्यत्र अकारः अस्ति, ऊह् इति ऊठ् अस्ति। वयम् एतत् पूर्वतन स्टेप् जानीमः चेत् अत्र ऊठ् ऊकारः ऊठः ऊकारः अस्ति। अतः एत्येधत्यूट्सु इत्यनेन इदानीं वृद्धिः भवति। अकार ऊकारयोः वृद्धौ पृष्ठौहस् इति। तदनन्तरं पुनः सकारस्य ऋत्वं भवति, रेफस्य विसर्गः। वस्तुतः इदं कार्यद्वयम् अनन्तरमेव भवति। किमर्थं, त्रिपाद्याम् अस्ति, ऋत्वं विसर्गः च त्रिपाद्यां। सो अत्रैव भवेत् एत्येधत्यूट्सु इति वृद्धिः। अत्र वृद्धिः भवति इति कथं ज्ञायते इति चेत् पूर्वं गन्तव्यं। तत्र पूर्वतन स्तरे अस्माभिः वाह ऊठ् इत्यनेन ऊठ् आदेशः कृतः, अतः अत्र वृद्धिः क्रियते। पूर्णां प्रक्रियां यदा जानीमः तदा एवं सम्पूर्णम् अवगमनं भवति। किन्तु एतत् सर्वं कदा ज्ञायते? अत्र पृष्ठं वाहयति इत्यत्र कश्चित् कृत् प्रत्ययः अस्ति, अतः कृदन्ताः ज्ञातव्याः। तदनन्तरम् अत्र सुप् प्रत्ययः योजितः अस्ति, तदर्थं सुबन्तप्रकरणं ज्ञातव्यं। तदनन्तरमेव एतत् सर्वमपि वयं ज्ञातुं शक्नुमः। So when we don't know the previous steps,
we have to make some adjustments in understanding. So when we give, say, prashtha, uhaha at this stage, it is difficult to explain what is this oot and where are we getting this oot from. Okay, so there are two things which can be done. Either you put in that additional effort to go back and understand everything, or you suspend your questions to a particular level. ओ अस्तु ऊह इति यत्र अस्ति तत्र ऊठ अस्ति इति ज्ञात्वा अस्माभिः इदानीं सन्धिः क्रियते. अग्रे किञ्चित् कालानन्तरं यदा सुबन्तप्रकरणं वयं पठामः तदा एतत् सर्वं ज्ञायते इति. यदि विशेषतः ज्ञातव्यमेव इति इच्छा अस्ति तर्हि एवम् अत्र बहूनां सूत्राणाम् अर्थः ज्ञातव्यः. वस्तुतः वाह ऊठ इत्यस्य कः अर्थः इत्यादि सर्वं ज्ञातव्यं भवति. Will this oot happen only if vah is preceding? The vah itself will get oot as the adesha. Vahaha iti shashti. So the term, this one vah, when there is this, there are specific conditions. Okay, what we call another samya called the bhasamya. So when it is followed by specific pratyayas, this vah will get oot as the adesha. What is oot? Oot is ukara which replaces the vakara. That is oot. That's all. So how do we identify at this stage? We just see wherever there is uh in words like this, prashthavah, dityavah, etc. In such words there is oot. That is all we can know specifically now. Okay, so once we go ahead we will understand more about oot and how exactly we are getting oot. सर्वेषु सुप्रत्ययेषु ऊठ भवति वा इति चेत् न भवति. मया सप्ताहे दर्शितं तत्र विश्ववाट्, विश्ववाहौ, विश्ववाहः, विश्ववाहं, विश्ववाहौ, विश्वौहः. So it gets only in specific pratyayas. Okay, yatra tatra औकारः श्रूयते तत्रैव ऊठ अस्ति, अन्येषु ऊठ न भवति. तत्र पश्यामः चेत् अजादि प्रत्ययाः शसः आरभ्य ये अजादि प्रत्ययाः सन्ति. So if we look at विश्ववाह, so यत्र यत्र अयम् औकारः अस्ति, विश्वौहः अत्र अस्ति, अत्र सर्वत्र अस्ति. And this one अत्रैव ऊठ अस्ति, अत्र सर्वत्रापि विश्व ऊहः विश्वौहः, विश्व ऊहा विश्वौहा, विश्व ऊहे विश्वौहे, सर्वत्रापि ऊठ अस्ति. यत्र तु वा इत्येव श्रूयते तत्र ऊठ नास्ति. So there are specific conditions in which the vakara gets converted into an ukara. That is called oot. That is not the only condition for oot also. Okay, so there are other kinds of oot. अन्येषामपि ऊठ आदेशः भवति, किन्तु अस्माभिः इदानीं यदधीयते तत्र इदमेव दृश्यते. इदानीम् अत्र आगच्छामि चेत् अयमेव प्रश्नः, सम्प्रसारणं नाम किम् इत्यादि भवति चेत् अस्मिन् स्तरे तत्सर्वं वयं ज्ञातुं न शक्नुमः. So samprasarana, we need to go a long way to understand what is samprasarana, where do we get samprasarana and so on. अत एव मया एतत् पूर्वं नोक्तं, किन्तु बहुभिः पुनः पुनः पृष्टम् इत्यतः इदम् उच्यते. अत्र ये प्रश्नाः सन्ति तेषाम् उत्तराणि अग्रे लप्स्यन्ते. ओके, अग्रे गच्छामः. इदानीम् अत्र एत्येधत्युट्सु वृद्धिरेचि इत्येतयोः सूत्रयोः अवगमनकाले अस्माभिः उत्सर्गः अपवादः एतस्यापि ज्ञानं प्राप्तम्. उत्सर्गः नाम कः, अपवादः नाम कः. निरवकाशत्वम् अपवादस्य बीजम्.
यत्र सर्वत्र अचिपरे गुणे प्राप्ते तत्र वृद्धिरेचि इत्यनेन एचिपरे वृद्धिः विधीयते। यत्र एकस्य सूत्रस्य निमित्तानि सर्वाणि अपि अन्य सूत्रस्य निमित्तेषु अंतर्भवन्ति। When all the conditions for a particular sutra are a subset of the conditions for a wider sutra, a sutra which is more widely applicable, tada यस्य अवकाशः न्यूनः अस्ति तत् सूत्रम् अपवादसूत्रं भवति। गुणस्य बहुत्र अवकाशः अस्ति, अवर्णात् अचिपरे सर्वेषु अज्वर्णेषु परेषु अवकाशः अस्ति, वृद्धेः तु एच् वर्णेषु परेषु एव अवकाशः, अतः गुणं बाधित्वा वृद्धिः भवति। एवमेव सवर्णदीर्घः अपि अकारस्य विषये, अकारात् सवर्णे अकारे परे सवर्णदीर्घः अपि गुणस्य बाधकः भवति। सवर्णदीर्घः गुणस्यापि बाधकः, यणः अपि बाधकः। अवर्णात् सवर्णे अकारे परे गुणे प्राप्ते तस्य अपवादत्वेन सवर्णदीर्घः भवति। इक् वर्णेभ्यः सवर्णे इक् वर्णे परे यणादेशे प्राप्ते अपवादत्वात् सवर्णदीर्घः भवति। पुनश्च गुणस्य बहुधा अपवादः, तस्य अपवादः इत्येवं परम्परामपि दृष्टवन्तः। आदौ अवर्णाद् अचिपरे गुणः प्राप्नोति, तं बाधित्वा अवर्णात् एचिपरे वृद्धिः प्राप्नोति, वृद्धिम् अपि बाधित्वा उपसर्गस्य अवर्णात् एङादौ धातौ परे पररूपं प्राप्नोति, तस्यापि अपवादत्वेन विशिष्टं धातुद्वयं यत्र एति एधति इण् एध एतौ एव स्तः तत्र पुनः एत्येधत्युट्सु इत्यनेन वृद्धिः प्राप्नोति इति व्यवस्था। एति एधति उट्, तत्र एति एधति एतयोर्विषये वृद्धिः पररूपस्य अपवादः भवति, ऊठः विषये तु गुणस्य अपवादः भवति। इत्येतावत् ज्ञातवन्तः। अद्य वृद्धिसन्धेः विषये अग्रे जानीमः। एत्येधत्युट्सु इति सूत्रस्य विषये कश्चित् लघु अंशः अवशिष्टः अस्ति। ततः वृद्धिविधायकानि अन्यानि कानिचन वार्तिकानि सन्ति, तेषां विषये अपि अद्य वयं पठामः। एत्येधत्युट्सु इति सूत्रे किमुक्तम् अस्माभिः? एजाद्योः एत्येधत्योः ऊठि च परे। अत्र एजाद्योः एत्येधत्योः इत्यस्ति। कः अर्थः? वृद्धिरेचि इत्यतः एचि इति अनुवर्तते, तच्च एति एधति एतयोः विशेषणं भवति। सो एजादि इस् क्वालिफैयिंग एति एंड एधति इत्युक्ते इण् धातोः रूपं भवेत्, एध धातोः रूपं भवेत्, तच्च एजादि भवेत्। एच् ए ओ ऐ औ एते वर्णाः एव आदौ भवेयुः इति नियमः। तत्र एजाद्योः किम् इति पृच्छ्यते। So this is a standard construct in व्याकरण। एकं सूत्रं वयं यदा पठामः तदा भिन्नेषु स्तरेषु तस्य अवगमनं भवति। आदौ वयं किं पठामः? सूत्रं, सूत्रे कानि पदानि सन्ति, कानि पदानि अनुवृत्त्या लभ्यन्ते, तेषां मिलित्वा कः अर्थः भवति। सो प्रथमं सोपानं भवति सूत्रस्य अर्थः कः इति ज्ञानम्। द्वितीयसोपाने किं भवति? उदाहरणम्। एवम् अर्थः ज्ञातः, अस्य
लक्ष्यं किम्, उदाहरणं किम् इति पठामः। तदनन्तरं किं जानीमः, तत्र अन्यैः सूत्रैः सह सम्बन्धः, यथा एत्येधत्यूट्सु इति सूत्रं ज्ञातं। सूत्रस्य अर्थः कः? अयम् अर्थः, अवर्णाद् एजाद्योः एत्येधत्योः ऊठि च परे वृद्धिः एकादेशः भवति इत्यर्थः ज्ञातः। तदनन्तरं किं ज्ञातम्? उप एति उपैति इत्यत्र सूत्रस्य प्रवृत्तिः भवति। उपएधते उपैधते, पृष्ठ ऊहः पृष्ठौहः इत्येवं सूत्रस्य उदाहरणानि ज्ञातानि। तदनन्तरं किमर्थम् इदं सूत्रमस्ति, वृद्धिरेचि इत्येव कर्तुं शक्यते वा इति प्रश्ने उत्पन्ने मध्ये पररूपम् अस्ति, पररूपस्य अपवादरूपेण इदं सूत्रमस्ति इत्यपि ज्ञातवन्तः। अग्रिमं सोपानं भवति सूत्रस्य अध्ययने, तस्य नाम अस्ति दलकृत्यम्। सो दलकृत्यम् इत्यस्य वस्तुतः अर्थः दलं, दलं नाम पुष्पाणां तत्र पृथक् पृथक् खण्डाः, the petals of a leaf are called dala, अथवा खण्डः, a piece, small pieces of something is also called a dala. यदा व्याकरणे दलकृत्यम् इति वदामः, तस्य वस्तुतः सूत्रस्य सूत्रं खण्डं खण्डं कृत्वा तस्य परिशीलनम्. So it is something which is a deconstruction of a sutra. सूत्रे एतावन्ति पदानि सन्ति चेत् एतत् सर्वमपि अपेक्षितं वा, किमर्थम् एवं विशिष्य उच्यते इति परिशीलनं यत्र क्रियते तस्य दलकृत्यम् इति नाम भवति. So it is a literal piece by piece analysis of the sutra. For example, in this sutra, atra kim prithyate ejadyoh kim. So the standard structure of doing dalakritya is to ask a question. Ejadyoh kim. Asya vakyasya kaha arthaha? Atra ejadyoh etyedhatyoh iti kimartham uchyate. Why are you specifying ejadyoh etyedhatyoh? Atra etat padam nishkasya avarnat etyedhatyoh uthi cha pare vruddhih ekadeshah syat ityetavan matram vadamah chet kaha kleshah. उपएति इत्यत्र भवति, अवर्णः अस्ति, इण् धातु रूपम् अस्ति, अत्र वृद्धिः भवति। भवद्भिः यद्यद् उदाहरणं दत्तं तत् सर्वं सिद्ध्यत्येव। विशिष्य एजाद्योः इति किमर्थम् उच्यते? What is the purpose of including this specific word एजाद्योः as a part of the sutra? साक्षात् सूत्रे भवति अथवा अनुवृत्त्या भवति, तस्य अपेक्षा का अस्ति इति प्रश्नस्य आशयः। एजाद्योः किम् सूत्रे, एत्येधत्यूट्सु इति सूत्रे एचि इति अनुवर्त्य, वृद्धिरेचि इति सूत्रात् एचि इति अनुवृत्तिः स्वीक्रियते। एजाद्योः एत्येधत्योः इति विशेषणत्वेन तस्य सन्निवेशः कृतः अस्ति वृत्तौ। किमर्थम् उच्यते इति प्रश्नस्य आशयः। एजाद्योः किम्, तस्य उत्तरं किमस्ति? उपेतः इति उत्तरं। सो वयम् अत्र लघुकौमुदीं पश्यामः चेत् this is how a traditional, all traditional texts will have dalakritya. Okay. तावदेव, there are no long explanations. तत्र शास्त्रग्रन्थेषु दीर्घं वाक्यं न भवति, एतावदेव भवति। एजाद्योः किम् उपेतः मा भवान् प्रेदिधत्। सो एकं प्रश्नं पृष्ट्वा एकम् उदाहरणं दीयते, तावदेव दीयते।
तत्र कः किं तात्पर्यम्? उपेतः इति उदाहरणम्। एजाद्योः किम् इति प्रश्नं पृष्ट्वा उपेतः इति उत्तरं दत्तम्। उपेतः इति किम्? उप इतः इण् धातोः लट्लकारे प्रथमपुरुषे द्विवचनान्तं रूपम्। इण् धातोः लट्लकारे किं रूपम्? एति इतः यन्ति, एषि इथः इथ, एमि इवः इमः इति रूपाणि। तत्र द्विवचने उप इतः इत्यस्ति। इदानीं यदि अत्र सूत्रे एजाद्योः इत्यस्य अनुवृत्तिः नास्ति, केवलम् अवर्णात् एत्येधत्योः ऊठि च परे वृद्धिः एकादेशः स्यात् इति यदि वदामः, अत्रापि अवर्णः अस्ति, इण् धातोः रूपमस्ति, तर्हि अत्रापि वृद्धिः क्रियते चेत् उपैतः इति रूपं स्यात्। यथा उपैति इत्यस्ति, अत्र उपैतः इति रूपं स्यात्। इदं न इष्यते, इदं साधुरूपं न। किं साधुरूपम्? उपेतः इति उप इतः आद् अचिपरे गुणं कृत्वा उपेतः इत्येव साधुरूपम्, उपैतः इति असाधुरूपम्। एतदर्थम् एजाद्योः इति विशेषणम् आवश्यकमस्ति. If we don't qualify etyedhatyoho with ejadyoho, what will happen? Even in upa itaha, we would have the possibility of vriddhi, which will lead to a wrong form. So to prevent that, it is essential to include ejadyoho. अतः एजाद्योः किम् इति प्रश्नः, उपेतः इति उत्तरम्। इदम् उत्तरं कौंटर एग्जाम्पल इत्युच्यते। एत्येधत्यूट्सु इत्येतत् कुत्र प्रवर्तते इत्यस्य उदाहरणम् उपैति. So upaiti is an example. This is where we are applying etyedhatyutsu. Whereas during dalakritya, we give a counter example. Where does etyedhatyutsu not apply? It does not apply in upetaha. Why? Even though we have akara, even though we have the in dhatu rupa, we don't have ejadi. This form is not starting with an H letter. Therefore, etyedhatyutsu will not apply here. So सूत्रस्य अवगमने कुत्र प्रवर्तते कुत्र न प्रवर्तते किमर्थम् इत्यपि ज्ञातव्यं, तदर्थम् इदं क्रियते. राइट? एति इत्यस्य विषये इदम् उदाहरणम्. एधते इत्यस्य विषये किम् इति प्रश्नः. तत्र वस्तुतः इतोपि किञ्चित् क्लिष्टं भवति उत्तरम्. किमर्थम् इति चेत् अत्र गत्वा धातुरूपं पश्यामः चेत्, so if you look at eti, so eti itah yanti, eshi itah itha, emi ivah imah, bahuni rupani santi yatra ejadi nasti. Right? We find many forms where you don't have an ekara or an aikara at the beginning. केषुचित् रूपेषु एकारः अग्रे आदौ अस्ति, केषुचित् ऐकारः अस्ति, केषुचित् नास्ति. बहुत्र एवं लभ्यते. किन्तु यत्र एधते इति पश्यामः, तत्र पश्यन्ति चेत् सर्वाणि रूपाणि अत्र एजादीनि एव भवन्ति. So you can go through the whole of this, all these forms. Everywhere you have either A or I. You do not have a form which does not have A or I. So now the question is, why are you making it a Visheshana to Edh also? Vyakarane, na kevalam Vyakarane, sarvatra shastre, tathaiva. Your Lakshana should be exact. It should cover whatever is required. It should not go overstep beyond what is required.
right? So इदानीम् एति इत्यस्य यत्र एजादि नास्ति तत्र एत्येधत् युट्सु इति न भवति। एध धातोः विषये कुत्र अस्ति उदाहरणम् इति चेत् तदपि उदाहरणं प्रयच्छति। मा भवान् प्रेदिधत् इति उदाहरणं। वस्तुतः अत्र प्र इदिधत् इत्यस्ति। साक्षात् एध धातोः रूपे सर्वत्र एजादित्वं निश्चयेन भवति, किन्तु एध धातोः निजन्त रूपं यत्र अस्ति निजन्तात् लुङ् लकारं कृत्वा, okay, this is a pretty complicated form. Nijanta lung lakara in association with this ma. Okay, yatra mang asti ma bhavan predidhat ma asti chet etat jananti va na jane ma bhoot इत्यादि रूपाणि सन्ति। मा भूत्, मा कार्षीः इत्यादि रूपाणि सन्ति। नमाङ्योगे इत्यनेन अत्र अडागम निषेधः इत्युच्यते। यत्र वयं मा इत्यस्य उपयोगं कुर्मः तत्र धातोः पूर्वं यः अकारः वा आकारः वा भवति सः न भवति इत्यर्थः। एवं मा शब्दम् उपयुज्य यत्र एध धातोः निजन्तात् लुङ् रूपम् ओके उपयुज्यते तत्र इदिधत् इति भवति। So you end up with a form of edha dhatu. This is still edha dhatu, but it is not ejadi. It is starting with an ikara. How to get to this form? It is a complicated prakriya. Don't worry about that. We have to just understand what is he trying to say. So in such a context, yatra ma ityasya upayogam kritva nijanta लुङ्लकार एधधातोः रूपं प्रयुज्यते तत्र प्र इदिधत् इति भवति। इदानीम् अत्र अवर्णः अस्ति, एधधातुः अस्ति, किन्तु वृद्धिः न इष्यते। अतः एधधातोः रूपम् अस्ति किन्तु एजादि नास्ति। अतः अनेन सूत्रेण वृद्धिः न भवति। आद्गुणः इत्यनेन गुणे कृते प्रेदिधत् इति रूपं भवति। सो इदं द्वयम् उपेतः मा भवान् प्रेदिधत् इति उदाहरणद्वयं यत्र एत्येधत्यूट्सु इति सूत्रं न प्रवर्तते। किमर्थं न प्रवर्तते? एजादि नास्ति। इण् धातोः रूपं वा एध धातोः रूपं वा एजादि अस्ति चेदेव अस्य सूत्रस्य प्रवृत्तिः, अन्यत्र अस्य सूत्रस्य प्रवृत्तिः नास्ति इति अत्र अर्थः। ओके, एतावदेव। अत्र वस्तुतः लघुसिद्धान्तकौमुद्यां एतादृश प्रश्नाः, this is basically trying to go into the sutra and analyzing if the sutra is well constructed or not. वैयाकरण सिद्धांत कौमुद्यां बहुधा क्रियते, यतोहि सिद्धांत कौमुदी सा। लघु सिद्धांत कौमुद्याम् अधिकतया न भवति, किन्तु किंचित् किंचित् मध्ये मध्ये सः प्रदर्शयति, येन शास्त्रस्य डेप्थ किम् इति अस्माभिः किंचिदिव अवगन्तुं शक्यते। So if we go into a deeper study of Vyakarana, for every sutra, every word they would have done such a detailed analysis. Kimartham evam uchyate? Etat nochyate chet kim bhavati? Because we are always seeing in forms, we should always be aware. Kim sadhu rupam na. Sutram kinchit parivartyate chet कः क्लेशः भवति इत्यादि ज्ञातुम् एतादृश चिन्तनेन बहु साहाय्यं भवति।
अत्र एकः प्रश्नः एचि इति अनुवृत्तिः अस्ति तत्र एजाद्योः इति किमर्थं केवलम् एचि इति किमर्थम् इति वस्तुतः अग्रे कुत्रापि अस्य उत्तरं मया दत्तमस्ति. So there is a slide ahead, but maybe I will show it here. All right. So whenever there is a Visheshana and Visheshya in Vyakarana, we cannot directly relate them to each other, right? What is Echi is separate and Eti, Edhati is separate. How do you relate them? So Echi says Ekara, Eti, Edhati says In Dhatu Rupam and Edh Dhatu Rupam. How do we relate the Visheshana Visheshya? Vastutaha Agrima Pathe idam asti Tadanta Vidhihi Tadadi Vidhihi iti. So we either take it as akaranta or we take it as akaradi. Yatra ekaha varnaha anyasya visheshanam bhavati tatra akarantaha iti va svikriyate akaradi iti va svikriyate. Tat katham iti agre agrima patheshu pashyamaha. Right? So it is there. I was just checking if it is there. So it will come later. Ataha idanim mastu. तत्र एचि इति यदा विशेषणं भवति तदा किम how is it qualifying by saying that H should be the beginning letter. It is not okay एधते इत्यत्र अन्ते एकारः अस्ति चेत् तेन प्रयोजनं नास्ति आदौ एकारः भवेत् अतः एजाद्योः एत्येधत्योः इति उच्यते. व्याकरणे सः सामान्यः नियमः. यत्र यत्र विशेषण विशेष्य भावः अस्ति एकः वर्णः अस्ति सः अन्ते भवेत् अथवा आदौ भवेत् इति निर्णयः क्रियते. तत् कथम् इति अग्रे वक्ष्यामि. इदानीम् अग्रे कानिचन वार्तिकानि सन्ति यैः वृद्धिसन्धिः विधीयते. प्रायः एतेषु सर्वेषु वार्तिकेषु विशिष्य कानिचन रूपाणि भवन्ति. So these vartikas deal with very limited cases, specific purvapada, specific uttarapada, etc. Yatha gavyutihi ityatra drishtam ekasyaiva padasya nirmanartham vartikam atrapi ekam padam va kanichana padani. So they are not generic rules which apply widely, kintu केषुचित् स्थलेषु यत्र वृद्धिः भवति तादृशं पदं बहु प्रसिद्धम् अस्ति, संस्कृत भाषायाम् उपयुक्तम् अस्ति. तेषां सिद्ध्यर्थं कानिचन वार्तिकानि सन्ति, तानि पठामः. अक्षात् ऊहिन्याम् उपसंख्यानम् इति प्रथमं वार्तिकम्. बहु सरलं. वार्तिकस्य अवगमनं सूत्रस्य अवगमनापेक्षया बहु सरलं भवति. So akshat uhinyam. So aksha shabdah asti. Tasmat uhini iti shabde pare. Upasankhyanam yojanam nama vruddhihi bhavati iti tasyapi yojanam karaniyam ityarthah. So aksha shabdat uhini shabde pare purva parayoho vruddhihi ekadeshah bhavati. So aksha uhini. Atra kim bhavet? आद् गुणः इति गुणः वस्तुतः भवेत्. गुणस्य अपवादत्वेन अत्र वृद्धिः विधीयते. अक्षौहिणी इति रूपम्. तत्रैव षकारः अस्ति अतः अग्रे नकारस्य णत्वं भवति चेत् अक्षौहिणी बहु प्रसिद्धं पदमस्ति. अक्षौहिणी इति तत्र वृद्धिः वस्तुतः गुणः भवति चेत् अक्षौहिणी इति रूपं स्यात्. प्रयोगः तु अक्षौहिणी इत्यस्यैव. अतः अनेन वार्तिकेन विशिष्य वृद्धिः विधीयते. गुणस्य अपवादः. Instead of guna we are doing वृद्धि. So अक्षौहिणी इत्यस्य अर्थः प्रायः ज्ञायते. सेनायाः प्रमाणम्. It refers to a specific measure of army. तत्र सेनायां चत्वारि अंगानि भवन्ति. गजः, रथः, अश्वः, पदातिः इति चत्वारि अंगानि भवन्ति सैन्यस्य. तत्र एका अक्षौहिणी इत्युक्ते
एतावन्तः हस्तिनः गजाः 21,000 तदुत्तरं 70,800 एतावन्तः गजाः तावन्तः एव रथाः 65,000 दशोत्तर-600 अश्वाः घोटकाः इत्युक्ते अश्वाः लक्षादूर्ध्वं 9,35,50 350 1,09,350 एतावन्तः पदातयः पद्भ्यां ये युद्धं कुर्वन्ति ते योधाः एवम् आहत्य एतावन्तः सन्ति चेत् एका अक्षौहिणी इत्यस्ति तत्र समरशास्त्रेषु उच्यते प्रसिद्धमस्ति महाभारतयुद्धे कौरवाणाम् 11 अक्षौहिणी सेना पाण्डवानां 7 अक्षौहिणी इति अक्षौहिण्याः इदं प्रमाणं भवति अग्रे अग्रिमं वार्तिकमस्ति एकमेव पदम् अस्य वार्तिकस्य उदाहरणम् अक्षौहिणी इति एकमेव पदम् अन्यत् किमपि उदाहरणं नास्ति बिकॉज़ इट इज स्पेसिफिक टू अक्ष प्लस ऊहिनी and also अन्यदपि वदामि अत्र अक्षौहिणी इति शब्दस्य यः अर्थः तस्य तत्र अवयवानां यः अर्थः तत्र परस्पर सम्बन्धः भवेत् इति नास्ति संस्कृते यौगिकाः शब्दाः अधिकाः यौगिकशब्दः इत्युक्ते तत्र निष्पत्तिं दृष्ट्वा तेषाम् अर्थः अवगन्तुं शक्यते so derived words where we look at the derivation and we are able to say why it is called so majority of words in Samskrita are of that kind तत्र विशिष्य धातुभ्यः तेषां निष्पत्तिः भवति तत्र किमर्थं तस्य तन्नाम इत्यपि वक्तुं शक्यते किन्तु सर्वत्र तथैव इति नास्ति अक्षौहिणी इत्यत्र अक्ष इत्यस्य कः अर्थः ऊहिनी इत्यस्य कः अर्थः there is no relation directly to aksha or uhini and akshauhini we are just showing a breakup and how it is derived but it is not compulsory prayena bhavati in 95% of cases in Samskrita तत्र अवयवेषु अथवा प्रकृति प्रत्ययानां यः अर्थः स एव अर्थः आहत्य पदस्य अपि भवति किन्तु कदाचित् तथा न भवति तत्र अवयवाः केवलं व्युत्पत्त्यर्थम् अथवा निष्पत्त्यर्थं प्रदर्श्यन्ते तस्य अर्थस्य साक्षात् अन्वयः भवेत् इति नास्ति नियमः अग्रिमं वार्तिकमस्ति प्रादुहोढोढ्येषयिष्येषु इति इट्स् अ टंग ट्विस्टर प्रात् इति पंचमी प्रात् ऊह ऊढ ऊढि एष एष्य एतेषु परेषु अत्र पदद्वयमस्ति प्रात् इति पंचमी ऊहोढोढ्येषयिष्येषु इति सप्तमी एकादेशाधिकारे पंचमी सप्तमी अक्षात् ऊहिन्यां प्रात् ऊहोढोढेषयिष्येषु इति पंचमी सप्तमी प्रात् इत्यस्य कः अर्थः प्र इति उपसर्गः तस्मात् एतेषु पंचसु पदेषु परेषु सो ऊह ऊढ ऊढि एष एष्य एतेषु परेषु वृद्धिः एकादेशः भवति सो वी विल हैव वृद्धि इत्यर्थः प्र ऊहः प्रौहः तत्र प्रकृष्टः ऊहः अत्र ऊहः इत्यस्य a guess or a logically derived conclusion ityarthah. So prakrishtah uhah prauhah. Uh iti dhatoh ghai pratyayantah shabdah. Atra gune prapte gunam badhitva anena vruddhihi bhavati.
प्रऊढः प्रौढः अयं शब्दः प्रसिद्धः। वह धातोः क्त प्रत्ययः अत्र अस्ति। ऊढ he who has grown up, he who has matured इत्यर्थः, प्रवृद्धः। तत्र प्रऊढ इत्यत्र गुणं बाधित्वा अनेन वृद्धिः भवति। प्रऊढिः प्रौढिः वह धातोः क्तिन् प्रत्यये कृते all these are कृदन्त शब्दस्। ऊह ऊढ ऊढि एष एष्य पञ्च अपि कृदन्त शब्दाः। तत्र कश्चित् धातुः कश्चित् प्रत्ययः अस्ति। तत्र प्रौढिः इत्यस्य सामर्थ्यं प्रगल्भता, so it is somebody who is extremely capable or even a bit arrogant or overconfident इत्यर्थः अपि अत्र भवति। प्रौढिः इति पदम्। अत्र सर्वत्र अकारात् ऊकारे परे गुणस्य अपवादत्वेन वृद्धिः विधीयते। गुणापवादः, so all these three cases are an apavada to guna, गुणादेशस्य अपवादः। अग्रे द्वयमस्ति एषः एष्यः। अत्र एषः इति इष धातोः घञ् प्रत्ययः। सो प्र एषः प्रैषः, सो प्रैषः इत्यस्य प्रेषणं टु सेण्ड् इत्यर्थः। मर्दनं टु कंट्रोल or to stamp over somebody इत्यर्थः अपि अस्ति। अत्र प्र एषः प्रैषः इति भवति। प्र एष्यः प्रैष्यः, तस्मादेव इष धातोः ण्यत् प्रत्ययः भवति चेत् एष्यः इति भवति। तत्र वृद्धौ भृत्यः इत्यर्थः। प्रैष्यः अ सर्वेंट इत्यर्थे इदं पदम्। अत्र पररूपस्य अपवादः। यथा एत्येधत्यूट्सु इत्यत्र उपैति उपैधते अवर्णान्ताद् उपसर्गात् एङादौ धातौ परे। अत्र धातुः अस्ति, धातोः आदौ एकारः अस्ति चेत् तत्र पररूपं भवेत्। यथा प्रेषणं प्रएषणं प्रेषणम् इत्यत्र यथा पररूपं भवति एवम् अत्रापि पररूपे प्राप्ते अनेन वार्तिकेन वृद्धिः विधीयते। सो ऊह ऊढ ऊढि इत्यत्र गुणे प्राप्ते वृद्धिः विधीयते। एष एष्य इत्यत्र पररूपे प्राप्ते वृद्धिः विधीयते। So finally it is overruling other possible karyas and giving vruddhi specific to these 5 words. अत्र अहं पुनः पुनः वदामि किमर्थम् इति प्रश्नः व्याकरणाध्ययने न भवेत्। इत्युक्ते किमर्थं विशिष्य अत्र वृद्धिः एव भवेत् इति चेत् प्रयोगे तथा अस्ति इत्येव उत्तरम्। It is not that the Vartikakara wanted to introduce some variety, so he thought, okay, let me change these a bit from the norm. अपवादः इति व्याकरणे किमर्थं भवति इति चेत् प्रयोगे तथा अस्ति। यदि प्रयोगे अक्षोहिणी इत्येव शब्दः आसीत् तर्हि तत्र अस्माभिः वार्तिकस्य आवश्यकता एव नासीत्। प्रयोगः अक्षौहिणी इत्यस्ति, व्याकरणेन प्रयोगस्य समर्थनं कर्तव्यम् इति धिया एव तत्र विशिष्य बहु प्रयत्नं कृत्वा वार्तिकं निर्मितमस्ति। प्रयोगशरणाः वैयाकरणाः इति संस्कृत व्याकरणस्य विशिष्य the actual general perception is probably different. They think that language has to fit into grammar, which is true in some sense. यदा सामान्याः वयं सम्भाषणं कुर्मः लिखामः तदा अस्माभिः व्याकरणम् अनुसृत्य प्रयोगः कर्तव्यः। किन्तु आदौ यदा व्याकरणं कृतं कथं कृतम् इति चेत् प्रयोगम् अनुसृत्य एव व्याकरणं कृतं। पाणिनिः यदा सूत्राणि निर्मितवान्, वार्तिककारः यदा किञ्चित् परिष्कारं कृतवान्, किमर्थम् अथवा कथं कृतवन्तः इति चेत्
प्रयोगः एवमस्ति यदा व्याकरणं कृतं ततः पूर्वमेव महान् वाङ्मयः आसीत् तत्र पतञ्जलिः महाभाष्यस्य कालः प्रायः फर्स्ट सेंचुरी BCE इति वदन्ति 2000 वर्षेभ्यः पूर्वमेव महाभाष्यं तत्र महाभाष्ये सः बहूनां ग्रन्थानां वैदिकानां लौकिकानाम् आवलिं ददाति so the span or the expense of Samskrita Vaidika and Laukika literature before grammar was very vast. Okay, this is a very important point to understand when we are appreciating grammar. If we don't understand this, we start feeling why so many small rules, why so many exceptions, why can't it all be uniform? So those are some questions which come. So the attempt of Vyakarana was not to make everything uniform. Vyakarana was just to document Prayoga as it was in the time of Panini and Patanjali and Vararuchi. Tada Prayogaha Praudhaha iti Kritaha. Kimartham iti चेत् देवभाषा प्रयोगः तथा अस्ति भाषा एव आदौ अनन्तरम् एव व्याकरणम् अतः भाषामनुसृत्य व्याकरणनियमाः कृताः न तु व्याकरणमनुसृत्य सर्वे प्रयोगाः अत एव एतादृश अपवादाः बहवः सन्ति यत्र प्रयोगः आसीत् तत्र अक्ष ऊहिनी सामान्यतः गुणः एव कर्तुं शक्यते इति वदामः चेत् सः दोषः किमर्थं भाषायां प्रयोगः तथा अस्ति तदर्थं वार्तिकं निर्मितम् इदानीं वयं ज्ञातुम् इच्छामः मया इदानीं किं प्रयोक्तव्यम् इति चेत् वार्तिकं ज्ञात्वा अस्तु अक्षौहिणी इत्येव शुद्धम् इति जानीमः सः क्रमः or the basis of Vyakarana is always Prayoga. So asking that question, why should there be Vriddhi, is not a valid question. There is Vriddhi. We are just trying to document it with the Vartika. Astu, idam dvitiyam Vartikam. So Akshaduhinyam Upasankhyanam ityasya ekameva udaharanam Akshauhini. प्रादुहोढोढ्येषु इत्यस्य पञ्चैव उदाहरणानि एतदतिरिच्य अन्यत् न भवति प्र इत्येव भवेत् एते पञ्च एव उत्तरत्र भवेयुः तदा एव अस्य वार्तिकस्य प्रवृत्तिः भवति इदानीं तृतीयं वार्तिकम् एक्सक्यूज मी जस्ट वन मोमेंट समयः अत्येति किन्तु अग्रिम शुक्रवासरे वर्गः नास्ति I will not be able to take next Friday अतः अद्य किञ्चित् 10 निमेषान् अधिकं स्वीकृत्य इतोपि एकं वार्तिकं तृतीयं चतुर्थं वार्तिकम् अस्ति अतः एतत् समापयितुम् इच्छामि यदि समयस्य अभावः अस्ति अन्यत् कार्यम् अस्ति तर्हि गन्तुमर्हन्ति मुद्रणं दृष्ट्वा कथञ्चित् शुक्रवासरे वर्गः न भवति अतः मुद्रणं दृष्ट्वा पठितुम् अर्हन्ति so if you have any other commitments you can leave but I would like to extend for just 10 or 15 minutes to complete these two vartikas so there is no class on Friday वृद्धि विधायकं तृतीयं वार्तिकम् अस्ति ऋते च तृतीया समासे इति अत्र पूर्वपदम् एतदेव भवेत् इति नियमः नास्ति अकारान्तं किमपि पदं भवितुमर्हति अवर्णात् ऋत शब्दे परे ऋत इति शब्दः अस्ति चेत् तृतीया तत्पुरुष समासे सो अत्र उत्तरपदं ऋत इत्येव भवेत् अपि च तृतीया तत्पुरुष समासः इति विशिष्य नियमः अस्ति तत्र वृद्धिः एकादेशः भवति इति वार्तिकस्य अर्थः उदाहरणं सुख ऋत
सुख इति अकारान्तः शब्दः ऋत इत्यस्ति सुखेन ऋतः ऋ गतौ इति धातुः ऋतः इत्यस्य गतः प्राप्तः so reached comfortably or he went comfortably इत्यर्थे सुखेन ऋतः इति तृतीया समासः अस्ति अत्र सुख ऋत सो ऋते च तृतीया समासे सुख इति अकारान्तः शब्दः ऋत शब्दः अस्ति अ प्लस ऋ आद्गुणः इत्यनेन गुणे अर् इति भवेत् बट अत्र वृद्धिः भवति इति उक्तत्वात् आकारः वृद्धिः सः अपि रपरः भवति उरण् रपरः इत्यत्र अ इ उ सो अ कैन बी ह्रस्व और दीर्घ तत्र नियमः नास्ति अतः ऋकारस्य स्थाने यदा आकारः आदेशः भवति सः अपि रपरः भवति अतः आर् इति वृद्धिः अर् इति गुणः आर् इति वृद्धिः सो सुख ऋतः सुखार्तः इति शब्दः भवति ऋते च तृतीया समासे इति वार्तिकेन ऋतशब्दे परे वृद्धिः भवति अयमपि गुणस्य अपवादः सो उरण् रपरः इति आकारः वस्तुतः वृद्धिः इत्युक्ते आकारः सः रपरः भवति आर् इति आदेशः सो सुखेन ऋतः सुखार्तः कष्टेन ऋतः कष्टार्तः he came or he reached with great difficulty ityadi so there can be a few possible words it because the purva pada is not fixed it can be akaranta yadi तत्र तृतीया समासस्य संभवः अस्ति तर्हि एवं रूपस्य निष्पत्तिः भवितुम् अर्हति अत्र प्रश्नः क्रियते तृतीया इति किम् तृतीया समासे एव वृद्धिः भवति परमर्थः तृतीया तत्पुरुष समासे एव इदं वार्तिकं प्रवर्तते परमः ऋतः so among those who went he is the greatest इत्यर्थे परमः इति कर्मधारय समासः विशेषणं विशेषण पूर्वपद कर्मधारयः तत्र परम ऋत इति स्थिते गुणः एव भवति वृद्धिः न भवति सो परमर्थः इत्येव रूपं परमार्थः इति न भवति तृतीया समासे एव सुखार्थः कष्टार्थः इत्यादि वृद्धिः भवति परम ऋत परमर्थः इत्यत्र आद्गुणः यतोहि अत्र तृतीया तत्पुरुष समासः नास्ति अन्तिमं वार्तिकम् अस्ति प्रवत्सतर कंबल वसनार्ण दशानां ऋणे तत्र प्रादुहोढोढ्यशैष्येषु इत्यत्र प्रात् इति पूर्वत्र एकः एव शब्दः उत्तरत्र ऊह ऊढ ऊढि इति बहवः शब्दाः आसन् अत्र ऋणे इति सप्तमी अस्ति ऋणशब्दे परे इत्यर्थः सो प्रवत्सतर कंबल वसन ऋण दश okay so etesham shabdanam so when these are the purva pada rina shabde pare vruddhi ekadeshah bhavati so there will be vruddhi instead of guna again when rina is the uttara pada ete sarve akaranta shabdaah akarat ऋकारे परे आद्गुणः इत्यनेन गुणे प्राप्ते अनेन वृद्धिः विधीयते सो गुणस्य अपवादः अयमपि सो प्रऋणं प्राऋणं सो प्रकृष्टं ऋणं सो ऋणं इज अ लोन यत् प्रत्यर्पणार्थम् अन्येभ्यः स्वीक्रियते तद् ऋणं भवति प्रकृष्टं ऋणं
So a very heavy debt or a great debt is called praranam. DEBT, debt or a loan is rina. So praranam, praranam. सर्वत्र आर् इति वृद्धिः आदेशः भवति. वत्सतर ऋणं वत्सतरार्णम्. So वत्सतरः, वत्सः इत्युक्ते गोः शिशुः. Calf is called vatsa. When that vatsa reaches a specific stage, it is called vatsatara. It's like an adolescent bull is called vatsatara. It is no longer a calf, but it is not yet full grown. So tadrishaha vatsataraha tasya rinam. Either you borrow a vatsatara itself or you borrow some money to buy a vatsatara. So tad rinam. सः तादृशः यदि किंचित वर्धते तदा क्षेत्रेषु बहुपयोगी भवति. अतः तस्य ऋणम् इत्यर्थे वत्सतरार्णम् इति रूपम्. कंबल ऋणं कंबलार्णम्. कंबल is a blanket. So कंबलः एव ऋणत्वेन स्वीक्रियते अथवा कंबलस्य क्रयणार्थं ऋणं स्वीक्रियते. उभयमपि वक्तुं शक्यते प्रसंगम् अनुसृत्य. कंबलार्णम्. एवं वसन ऋणं वसनार्णम्. वसनं नाम वस्त्रम् इत्यर्थः. सो वस्त्रस्य ऋणं. सो वसनार्णम्. ऋण ऋणं ऋणार्णम्. सो ऋणार्णम् इत्युक्ते किम्? बहु वस्तुतः बहुत्र एकत्र ऋणं स्वीकृत्य तत् प्रतिदातुं न शक्यते चेत् तस्य दानार्थम् अन्यत्र ऋणं स्वीक्रियते. तत्र प्रतिदानार्थम् अन्यत्र. So you take a loan to pay off another loan. That is ऋणार्णम्. ऋण ऋणं ऋणार्णम्. दशार्ण इत्यत्र दश ऋण इत्यस्ति. अत्र वस्तुतः ऋणशब्दस्य लोन अथवा डेट इत्यर्थः नास्ति. दश ऋणानि इत्युक्ते दुर्गभूमयः. सो 10 फोर्ट्स् यत्र अस्ति सः देशः दशार्णः. दशार्णः इति प्राचीनभारते कस्यचित् प्रदेशस्य नाम. मेघदूते वस्तुतः तस्य विवरणमपि अस्ति. दशार्ण इति देशः. नदी अपि अस्ति दशार्णा. तत्र दश ऋणानि. ऋणम् इत्युक्ते जलधारा. So 10 smaller streams or tributaries which join to form a river. So तादृशी नदी दशार्णा. दशार्णः इति देशः, दशार्णा इति नदी. उभयत्रापि दश ऋण इति पदद्वयम् अस्ति. तयोः वृद्धिः भवति. एवञ्च प्रवत्सतर कंबल वसन ऋण दशानाम् एतेषां सर्वेषां शब्दानां ऋणशब्दे परे वृद्धिः भवति इति अनेन वार्तिकेन उच्यते. अत्र एते षट् एव उदाहरणानि. So as I said, all the vartikas have a very limited scope. In specific contexts, overruling the regular sandhi, a special vriddhi is being given. Okay. So adyatana grihakarye tavadev sandhehe vibhajanam. So be careful which is the sutra which gives or the vartika which gives the vriddhi. सर्वाणि अपि वृद्धेरेव उदाहरणानि. तत्र इदानीं सूत्रद्वयम् अधीतं, चत्वारि वार्तिकानि अधीतानि. केन सूत्रेण केन वा वार्तिकेन वृद्धिः इति वक्तव्यम्. अत्र समापयामः. अस्तु. येनाक्षरसमाम्नाय अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्.
नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अस्तु, धन्यवादाः। अग्रिम सोमवासरे मिलामः। भानुवासरे अभ्यासवर्गः प्रायः भविष्यति, शुक्रवासरे वर्गः नास्ति।